On Pratasmaranam Stotram. प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरवृषभवाहनमम्बिकेशं खट्वागशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम्। प्रातर्नमामि गिरिशगिरिजार्धदेहं सर्गस्थिप्रलयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगब्रह्मण्यं सुब्रह्मण्यं षण्मुखनाथा सुब्रह्मण्यं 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 षण्मुखनाथा सुब्रह्मण्यं सुब्रह्मण्यं हर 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 सुब्रह्मण्यं शिव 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 सुब्रह्मण्यं हर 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 सुब्रह्मण्यं शिव शिव हर हर सुब्रह्मण्यं हर हर शिव शिव सुब्रह्मण्यं शिव शिव हर हर।